दिव्यार्भकाकृतिं शिखाबन्धत्रयोपेतं भैष्मीमध्वकरार्चितं श्रीगुरुभ्यो नमः श्रीहरये नमः। क्षेत्रस्वामिनं श्रीकृष्णं मुख्यप्राणञ्च प्रणम्य मंचस्थान् गुरुवर्यान् सादरं प्रणिपत्य तदनुज्ञया एव कार्यक्रमोऽयं प्रारभ्यते। प्रथमं प्रार्थयेयम् अहं कुलपतिवर्यान् श्रीनिवासवरकेडि महोदयान् प्रार्थये स्वीयम् आसनम् अलङ्कुर्वन्तु इति। तथैव संशोधनमन्दिरस्य निदेशकान् डॉक्टर ए.वी. नागसंबिगे महाभागानपि प्रार्थये आसनं स्वीकुर्वन्तु इति। कार्यक्रमस्य आदौ वेदोद्घाषणेन अयं कार्यक्रमः प्रारभ्यते। अतः वेद उद्घोषणार्थं विद्यार्थिनम् अत्र आह्वये। श्री गुरुभ्यो नमः। हरिः ओम। तव शरीरं पतयिष्मर्वन्तवा चित्तं वाचा इव द्रजीमान् तव शृङ्गानि विष्टिता पुरुष्टारण्येषु जर्भोरानाचरन्ति उपप्रागाच्छसानं वाज्यर्वाजे वज्री च मनसादीद्यानः अजः पुरो नीयतेर्नाभिरस्यानो पश्चात् कवयो यन्ति रेफाः उपप्रागात् परमं यत्सधस्तमर्वाङ् पितरं मातरं च अद्य देवाञ्जुष्टातमो हि गम्य अताशास्ते दाशिषे वार्याणि अस्य वामस्य पलितस्य होतोः। हरिः ओम्। धन्यवादः। इदानीम् आदौ संशोधनमन्दिरस्य उपनिदेशकान् श्रीयुत रङ्गनाथकट्टि महाभागान् प्रार्थये आगतान् अतिथिवर्यान् पूज्य श्रीचरणान् च स्वागतवाक्यैः स्वागतीकुर्वन्तु इति। श्री गुरुभ्यो नमः। कपिकटकधुरीणः कार्मुकन्यस्तबाणः क्षपितदितिजसैन्यः क्षत्रियेष्वग्रगण्यः जलधिरचितसेतुः जानकीतोषहेतुः पथि पथि गुणसान्द्रः पातु मां रामचन्द्रः। तपस्वाध्याय शुश्रूषा कृष्णपूजारतान् मुनीन् विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। मान्याः, महदिदं प्रमोदस्थानं यत् अस्मिन् दिवसे अस्मदाह्वानम् ऊरीकृत्य महान्तं श्रमं स्वीकृत्य अत्र आगताः सन्ति अस्माकं गुरुचरणाः श्री विश्वप्रसन्नतीर्थश्रीमच्चरणाः। एते संशोधनमन्दिरस्य सहसंस्थापकाः। एते अस्माकं गुरुचरणानां श्री श्री विश्वेशतीर्थश्रीमच्चरणानां प्रतिबिम्बभूताः सन्ति। नैककार्येषु सदा व्यापृताः एते महनीयाः। तथापि अस्मदुपरि कृपया आगता सन्ति। इदानीम् एते अयोध्यायां लोकाभिरामस्य रामस्य यत् प्रतिष्ठापनं भवति तत्र मग्नाः सन्ति। जनसेवा एव जनार्दनसेवा इति भावनया कर्म कुर्वन्तः सन्ति एते कर्मयोगिनः। एते अस्मान् अनुगृहीतुम् अस्माकं पुरतः उपस्थिताः सन्ति। सभक्तिश्रद्धम् अनन्तानन्त साष्टांग प्रणाम पुरस्सरं
एतान् प्रणिपत्य संशोधनमन्दिरपक्षतः युष्मत्पक्षतश्च एतेषां हृत्पूर्वकं स्वागतं व्याहरामि। स्वागतं स्वागतं स्वागतम्। एवम् अस्मिन् दिवसे अस्माकम् आह्वानम् अङ्गीकृत्य दूरतः देहलीतः हस्तिनावतीतः आगताः सन्ति केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतयः प्रोफेसर् श्रीनिवास वर्खेडि महाभागाः। एते अस्माकं गुरुचरणानां श्री श्री विश्वेशतीर्थश्रीमच्चरणानाम् अत्यन्तं प्रीतिपात्राः। गुरुचरणानां विशेषतः कृपाभाजः एते। गुरुचरणानां कृपा येषाम् उपरि भवति ते किं न साधयन्ति, सर्वमपि साधयन्ति। विषयेऽस्मिन् दृष्टान्तभूताः वर्खेडि महाभागाः। एते विद्यापीठे अध्ययनं समाप्य राष्ट्रीयसंस्कृतविश्वविद्यालये एग्जाम् कंट्रोलर् पदवीम् आदौ स्वीचक्रुः। तदनु हैदराबाद संस्कृत अकाडेमी मध्ये निदेशकपदवीम् अलञ्चक्रुः। पश्चात् कर्णाटकसंस्कृतविश्वविद्यालयस्य प्रभारीनिर्देशकाः अभूवन्। तदनु कविकुलगुरुकालिदास विश्वविद्यालयस्य कुलपतिपदवीम् अलञ्चक्रुः। इदानीं केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतयः सन्ति एव। एवम् उत्तरोत्तरपदवीप्राप्तिः तेषां गुरुचरणकृपाबलेन अभूत् इत्युक्ते नातिशयोक्तिः। एतेषां भव्यमार्गदर्शने अभिवृद्धिमार्गे गच्छन् अस्ति केन्द्रीयसंस्कृतविश्वविद्यालयः। एतेषां कृते संशोधनमन्दिरपक्षतः युष्मत्पक्षतश्च हृत्पूर्वकं स्वागतं व्याहरामि। अपि च वेदिकायां विराजमानाः सन्ति अस्माकं निदेशकमहाभागाः डॉक्टर ए वी नागसम्पिगे महाभागाः। अस्मद्गुरुचरणानाम् अत्यन्तप्रीतिपात्राः। येषां सारथ्ये एव संशोधनमन्दिरतः 50,000 ग्रन्थाः प्रकाशिताः सन्ति इत्येतदेव एतेषां सामर्थ्यं सूचयति। एतेषाम् अवधावेव 50 शोधच्छात्राः संशोधनमन्दिरपक्षतः विद्यावारिधिपदवीं प्राप्नुवन् इत्येतदपि एतेषां सामर्थ्यद्योतकमस्ति। प्रशासनचतुराणाम् एतेषामपि संशोधनमन्दिरपक्षतः हृत्पूर्वकं स्वागतं व्याहरामि। अपि च रामायणलोकार्पणकार्यक्रमेऽस्मिन् भागं धर्तुम् अन्यान्यप्रदेशतः अन्यान्यविद्वांसः आगताः सन्ति। वीरनारायणपाण्डुरङ्गी महाभागाः अचिरादेव आगच्छेयुः। एते वीरनारायणपण्डिरी महाभागाः बण्डी श्यामाचार्याः, डॉक्टर सत्यनारायणाचार्याः, एल् सुधीन्द्राचार्याः, तिरुमलकुलकर्णी महोदयाः तथा महान्तं श्रमं स्वीकृत्य तिरुपतितः एम् नारायणाचार्य महाभागाः आगताः सन्ति। अन्यान्यविद्वांसः आगताः सन्ति। अनेके शोधच्छात्राः अत्र सन्ति। तेषां समेषामपि संशोधनमन्दिरपक्षतः युष्मत्पक्षतश्च हृत्पूर्वकं स्वागतं व्याहृत्य वाग्व्यापारात् विरमामि। धन्यवादाः कट्टिमहाभागानाम्। इदानीं संशोधनमन्दिरस्य निर्देशकमहाभागान् प्रार्थये परिचयात्मकं तथैव कार्यक्रमस्य परिचयोपि तेन दीयते इदानीम्। अतः तान् प्रार्थये अत्र आगत्य कार्यक्रमस्य परिचयः तथैव पुस्तकानां च परिचयः दीयतामिति। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। अस्मद्गुरुचरणानां विश्वप्रसन्नतीर्थश्रीमच्चरणानां चरणननिलयोः साष्टाङ्गं प्रणिपत्य अधिमञ्चं विराजमानान् वर्खेडि महोदयांश्च प्रणम्य पुरतः उपस्थितान् विदुषश्च सम्प्रणम्य मया शोधिते विषये वाग्व्यापारयामि। मया शोधितः ग्रन्थः
वाल्मीकिरामायणस्य बालकाण्डव्याख्यानरूपः त्र्यम्बकमखिविरचितः। बालकाण्डस्य व्याख्या मया समशोधि। तत्र केचन विषयाः अत्यन्तं महत्त्वपूर्णाः विद्यन्ते। तत्र अहं किञ्चिदेव वाग्व्यापारयामि। अस्य ग्रन्थकर्तुः इदं महत्त्वपूर्णं व्याख्यानमस्ति। धर्मः सर्वस्य कारणीभूतः, धर्मेणैव जगत् सर्वं प्रवर्तते। रामचन्द्रः साक्षात् धर्मस्वरूपभूतः। तस्मात् रामायणस्य इयं व्याख्या धर्मस्वरूपप्रतिपादनपरा विद्यते इति तस्य अभिप्रायः विद्यते। भगवतः रामस्य यत् धार्मिकत्वं धर्मनिष्ठत्वं विद्यते तद् अव्यभिचरितं रूपं रामस्य भवति। तदेव मया साधु तत्र तत्र समर्थ्यते इति तेन प्रतिज्ञा व्यधायि। अयञ्च सप्तदशशतकीयः विद्यते। महाराष्ट्रप्रान्तीयः एकोजिराज्ञः अमात्यः आसीत् इत्यपि अस्माभिः अवगम्यते। अत्र व्याख्याने केचन अंशाः मया प्रस्तूयन्ते अधुना। तपस्वाध्यायनिरतम् इत्यत्र तपश्शब्दार्थं व्यनक्ति सह यद्दुस्तरं यद्दुरापं यद्दुर्गं यच्च दुष्करं तत्सर्वं तपसा साध्यं तपो हि दुरतिक्रमं। येन तपः अनुष्ठीयते तेन सर्वं दुष्करं साधयितुं शक्यते। तपसः इदमेव स्वरूपम्। असाध्यं दुस्साध्यं च साधयिष्यते तपसा। तपः किं रूपमिति जिज्ञासां विधाय सः वदति स्वाध्यायप्रवचने एवेति नाको मौद्गल्यः इति स्वाध्यायप्रवचनात्मकं तपः इति गेगीयते तत्र श्रुतिषु। तथैव सत्यमिति सत्यवचाराचीतरः इति सत्यवचनमेव तपः इत्यपि उच्यते। तपो न अनशनात् परमिति स्मृतिषु अनशनात्मकं तपः श्रूयते सर्वत्रापि। एवं तपसः नैकविधं स्वरूपं शास्त्रेषु गेगीयते। परन्तु वाल्मीकेः तपः कीदृशमासीत् इत्युक्तौ अनशनरूपं तपः इति तस्मिन् विषये पुराणेषु यत्र यत्र उल्लेखः भवति तत्सर्वम् उल्लिख्य भगवतः वाल्मीकेः अनशनरूपं तपः तेन अनुष्ठितमिति सः साधु समर्थयति। उत्तरत्र दशरथेन राज्ञा पुत्रार्थं तपः विहितमित्यपि श्रूयते। तेन विशिष्य तेन अश्वमेधयागः पुत्रकामेष्टियागश्च अनुष्ठितः। तस्मिन् विषये पुत्रस्य आवश्यकता कथमस्ति इति नैकानि पुराणवचांसि तेन उल्लिख्यन्ते। अन्ते मया मदीय टिप्पणी संयोजिता। तत्र मध्वभगवत्पादाचार्यैः भागवततात्पर्ये उच्यते पुत्रेण जयति लोकं सर्वः इति शास्त्रेषु विद्यते। परन्तु यतयः ब्रह्मवादिन्यः न पुत्रवन्तः, ब्रह्मवादिनीनां सन्तानं नास्ति, यतीनां सन्तानं नास्ति, तथापि तेषामपि सल्लोकप्राप्तिः भविष्यति। मध्वाचार्यैः इदमुच्यते अनपत्योपि सद्धर्मा लोकजिन्नात्र संशयः। पुत्रजन्म आवश्यकमिति सामान्योऽयं नियमः। यत्र तु पुत्राः न भविष्यन्ति येषां पुत्राः न सन्ति तथापि तेषां यदि पुण्यकर्माणि तैः अनुष्ठीयन्ते तर्हि अवश्यं स्वर्गादिप्राप्तिः मोक्षादिप्राप्तिश्च भविष्यति। तस्मात् ज्ञानम् आवश्यकं, ज्ञानेन मोक्षः, ज्ञानार्थं सत्कर्माणि अनुष्ठेयानि इति मध्वभगवत्पादाचार्यैः प्रतिपादितमस्ति। सः विषयः तत्र टिप्पण्यां मया एतादृशाः विषयाः नियोजिताः विद्यन्ते। अनन्तरं मया स्वीकृतः द्वितीयो विषयः ब्रह्मसूत्रवृत्तिः इति कश्चन प्रबन्धः मया शोधितः विद्यते। अयञ्च ग्रन्थः शङ्करभगवत्पादाचार्याणां साक्षात् शिष्येन प्रणीतः इति श्रूयते। परन्तु स्पष्टतया आदिम अन्तिमवाक्यपर्यालोचने तत्र तावदेव विद्यते। तत्र मङ्गलगीत्यादिकं न श्रूयते अस्माभिः, परन्तु ग्रन्थः विशिष्टः विद्यते इति अहं निवेदितुम् अभिलषामि। तत्र वैशिष्ट्यं किञ्चिदेव मया निरूप्यते। प्रतिसूत्रं विदुषा विद्वत्तल्लजेन तेन सूत्रगतानां पदानाम् अर्थः विमृश्यते। तत्र तत्र विमर्शः अपि क्रियते। उत्तरप्रस्थाने विद्यमाना विषयाः अपि तत्र संयोज्यन्ते। यथा पश्यन्तु भवन्तः,
यतो वा इमानि भूतानि जायन्ते इत्यादि श्रुतेः अस्य प्रपञ्चस्य जन्मादि यतः कारणात् भवति तद् ब्रह्मा। यतः अस्य जगतः जन्मादि भवति तद् ब्रह्म इति ब्रह्मणः लक्षणं द्वितीयसूत्रे यद् भगवता बादरायणेन उक्तं तदनेन उपस्थापितम्। अनन्तरम् एष सुधीः विलिखति इदञ्च तटस्थं लक्षणं स्वरूपं तु सत्यं ज्ञानम् इत्यादि इति। अनेन वयम् अवगच्छामः इदं लक्षणं तटस्थलक्षणं जगज्जन्मादिकारणत्वं यत् सूत्रकारेण प्रतिपादितं यत् सूत्रकारः प्रत्यपीपदत् जगज्जन्मादिकारणं ब्रह्मेति तत् तटस्थं लक्षणं। तटस्थं लक्षणं नाम लक्ष्य आवृत्तित्वे सति व्यावर्तकं यद् भवति तत् तटस्थलक्षणम् इत्युच्यते। यल्लक्ष्यवृत्ति व्यावर्तकं भवति तत् स्वरूपलक्षणम् इत्युच्यते। सत्यं ज्ञानमनन्तं ब्रह्म इति श्रुत्या यल्लक्षणम् अभीतं तत् स्वरूपलक्षणं। जगज्जन्मादिकारणत्वं तु तटस्थं लक्षणम् इति अत्र व्याख्याने तेन अभिहितमस्ति। इदं तटस्थलक्षणं तत्र शारीरकभाष्यस्य या व्याख्याप्रणाली विद्यते तत्र पञ्चपादिकायाम् अयं विषयः विमृष्टो विद्यते। पञ्चपादिकाकारः एतं विषयं विशिष्य विवृणोति। इदं तटस्थलक्षणं कथमित्युक्ते तत्र त्रयः पक्षाः भवन्ति। मायाविशिष्टं ब्रह्मकारणम् इति प्रथमपक्षः, मायाशक्तिमत् ब्रह्मकारणम् इति द्वितीयः पक्षः, मायैव कारणम् अपि ब्रह्मकारणम् इत्युपचर्यते तृतीयः पक्षः। तत्र पक्षत्रयं पञ्चपादिकाविवरणे उपस्थापितमस्ति। प्रथमपक्षस्य अयमाशयः रज्जुद्वयसमारोपेण सज्जुद्वयसमारोहेण बृहद्रज्जुनिर्माणवत् अत्र मायायाः ब्रह्मणश्च उपयोगः विद्यते। जगति सत्तास्फूर्त्यंशविषये ब्रह्मण उपयोगः, जाड्यांशे मायायाः उपयोगः, एवञ्च समप्राधान्यं मायायाः चितश्च ब्रह्मणश्च अयं प्रथमपक्षः। द्वितीयपक्षे तु मायायाः प्राधान्यं ब्रह्मणः अप्राधान्यम्। अत्रापि द्वयोः समावेशः जातः। तृतीयपक्षे मायाया एव प्राधान्यं ब्रह्मणस्तु अप्राधान्यम् इति तृतीयपक्षः। निरधिष्ठानकमायायाः अविद्यमानत्वेन मायार्थं ब्रह्मणः मायायाः अधिष्ठानरूपेण ब्रह्मणः उपयोगः इति कृत्वा तृतीयपक्षः तत्र उल्लिखितः। एवञ्च पक्षत्रयेपि शुद्धब्रह्मणः कारणत्वं न भवति इति दृष्ट्या इदं तटस्थं लक्षणं भवति इति तत्र प्रतिपादितमस्ति। एते विषयाः अत्र योजिताः सन्ति। स्वरूपलक्षणं नाम सत्यं ज्ञानम् अनन्तं ब्रह्म इति श्रुति प्रतिपादितं तटस्थं लक्षणं भवति इति तदपि अत्र निरूपितमस्ति। अनन्तरं शास्त्रोनित्वाधिकरणे तन्तोपनिषदं पृच्छामि इत्यादि श्रुत्या शास्त्रप्रमाणकत्वात् ब्रह्मणः अप्रामाणिकत्वं नास्ति इत्यर्थः इति आरभ्य विग्रहद्वयं प्रदर्शयति। शास्त्रस्य योनिरिति वा शास्त्रं योनिरस्य इति वा इति। यद्यपि शाङ्करभाष्ये द्वेधा विग्रहं प्रादर्शि। शास्त्रस्य कारणं द्वितीयसूत्रे जगज्जन्मादिकारणत्वम् उक्तं, तेन च यत् सार्वज्ञं सूत्रकारेण निरूपितं तस्य सम्भाविका युक्तिः अत्र प्रदर्श्यते। यतः सर्वस्यापि शास्त्रस्य कर्ता अतः सर्वज्ञः भवितुमर्हति इति सम्भाविकयुक्तिः। एवं द्वितीयं व्याख्यानं भवति शङ्कराचार्याणां शास्त्रं योनिः कारणमस्य अस्य ज्ञापनविषये विज्ञापनविषये शास्त्रमेव प्रमाणं भवति इति द्वितीयं व्याख्यानं। व्याख्याद्वयमपि अनेन व्याख्यानकारेण सङ्गृहीतमस्ति। एवं तत्र अनेके विषयाः प्रक्षिप्ताः निरूपिताः विद्यन्ते। द्वावपि इमौ ग्रन्थौ मया शोधितो विद्यतः। अस्य विस्तरेण व्याख्या तत्र लिखिता विद्यते, अपि च टिप्पणी लिखिता विद्यते, उपोद्घातः विलिखितः विद्यते। परन्तु मुद्रणं सामस्त्येन न जातमिदानीं। डेम्मी कापी कृतमस्ति। इतः परं 15 दिनाभ्यन्तरे सर्वस्यापि मुद्रणं भविष्यति। अस्मिन् प्रसङ्गे वर्खेडी महोदयाः अत्र उपस्थिताः। ते पूर्णप्रज्ञविद्यापीठस्य विद्यार्थिनः आसन्। अधुना अस्माकं कुलपतिपदे एते नियुक्ताः विद्यन्ते। तेषां पितृचरणाः अत्र विद्यन्ते। राघवेन्द्राचार्यः गुण्डाचार्याः इति प्रसिद्धाः ते अत्र समुपस्थिताः। पूर्णप्रज्ञशोधसंस्थाने एव वर्खेडी महोदयाः विद्यावारिधिशोधोपाधिं स्वीकृतवन्तः। अत्रैव ते विद्यार्थिनः आसन्। कञ्चित् कालम् अत्रैव शोधोपाधिः विद्यावारिधि डॉक्टरेट् पदवी तैः स्वीकृता विद्यते। एतं संस्मृत्य ते 50,000 रूप्यकाणि 50,000 रूप्यकाणि 50,000 रुपीस् एते
महानुभावाः इदानीं संशोधनमन्दिरं प्रति प्रयच्छन्तः सन्ति गुरुचरणानां तद्धनं समर्पयन्ति कस्यचन ग्रन्थस्य प्रकाशनार्थं तद्धनम् उपयोक्तव्यमिति तेषां मनीषा विद्यते ते गुरुचरणानां सविधे तत् समर्पयन्ति वयम् अत्यन्तम् अधमरणाः स्मः इति वयं निवेदयामः यद्यपि एतेषां ग्रन्थानां प्रकाशनार्थं समुचितं वित्तं वर्खेडि महाभागैः अस्माकं कृते कल्पितमस्ति इति वयं सर्वे तेषां कृते विशिष्य अधमरणाः इदानीं द्वितीयः विद्वान् यः भवति सः विषयोपस्थापनं करोतु इति अहं प्रार्थये उपरमामि वाग्व्यापारः धन्यवादाः। अत्र नैके जनाः कन्नड भाषा अनुसरणीयाः अतः ಕನ್ನಡ ಭಾಷೆಯಲ್ಲಿ ಸ್ವಲ್ಪ ನಾನು ಹೇಳ್ತಾ ಇದ್ದೇನೆ. ತುಂಬ ಜನ ಕನ್ನಡದಲ್ಲಿ ಕೂಡ ಇಲ್ಲಿದ್ದಾರೆ. ಇವತ್ತು ನಾವು 3 ಕಾರ್ಯಕ್ರಮವನ್ನು ಇಲ್ಲಿ ಆಯೋಜನೆ ಮಾಡಿದ್ದೇವೆ. ಒಂದು ಪ್ರಥಮವಾಗಿ ಪುಸ್ತಕ ಬಿಡುಗಡೆ ಕಾರ್ಯಕ್ರಮ. ಈಗ ನಾಗಸಂಪಿಗಾಚಾರ್ಯರು ಅದರ ಬಗ್ಗೆ ಸಂಸ್ಕೃತದಲ್ಲಿ ಹೇಳಿದ್ದಾರೆ. ಅದು ಸಂಸ್ಕೃತದ ಪುಸ್ತಕ, ಬಹಳ ಅಪರೂಪವಾದ ಪುಸ್ತಕ. ಅದಕ್ಕೆ ಧರ್ಮಾಕೂತಂ ಅಂತ. ಅಂದರೆ ಏನು ಅಂದರೆ, ರಾಮಾಯಣ ನಮಗೆಲ್ಲ ಗೊತ್ತುಂಟು. ರಾಮಾಯಣದಲ್ಲಿ ರಾಮನ ಪಾತ್ರದ ಬಗ್ಗೆ, ಸೀತೆಯ ಪಾತ್ರದ ಬಗ್ಗೆ ಎಲ್ಲ ಒಳ್ಳೆಯ ನಮಗೆ ಅದರ ಬಗ್ಗೆ ಚಿರಪರಿಚಿತ. ಆದರೆ ತ್ರ್ಯಂಬಕಮಖಿ ಅಂತ ಒಬ್ಬ ವಿದ್ವಾಂಸರು, ಬಹಳ ಪ್ರಾಚೀನರು, ಅವರು ರಾಮಾಯಣದಲ್ಲಿ ಸಂಪೂರ್ಣವಾಗಿ ಅಡಗಿದಂಥ ಧರ್ಮದ ವಿಷಯ, ಅದಕ್ಕೆ ಧರ್ಮಾಕೂತಂ ಅಂತ, ರಹಸ್ಯವಾಗಿರತಕ್ಕಂಥ ಧರ್ಮದ ವಿಷಯಗಳೇನಿದೆ ಅದನ್ನು ಬಹಳ ಸುಂದರವಾಗಿ ಹೊರಗೆ ಹೆಕ್ಕಿ ತೆಗೆದಿದ್ದಾರೆ. ಅದು ನಮ್ಮ ಕುಲಪತಿಗಳಾದಂತಹ ಶ್ರೀನಿವಾಸ ವರ್ಕೇಡಿ ಆಚಾರ್ಯರ ಕಣ್ಣಿಗೆ ಬಿದ್ದಿದೆ. ಅವರು ನಮಗೆಲ್ಲ ಒಂದು ಸೂಚನೆ ಕೊಟ್ಟರು, ಇದನ್ನು ನೀವೆಲ್ಲ ಸಂಪಾದನೆ ಮಾಡಿ, ತುಂಬ ಒಳ್ಳೆಯ ಗ್ರಂಥ, ಇದನ್ನು ಆದಷ್ಟು ಅದು ಈಗ ಸಿಗ್ತಾ ಇಲ್ಲ, ಸಮಾಜಕ್ಕೆ ಬಹಳ ಉಪಯೋಗವಾಗಿರತಕ್ಕಂಥ ಗ್ರಂಥ, ಹಾಗಾಗಿ ಅದನ್ನು ನೀವೆಲ್ಲ ಸೇರಿ ಇಲ್ಲಿ ಸಮಾಜಕ್ಕೆ ಕೊಡುವಂಥ ಪ್ರಯತ್ನವನ್ನು ಮಾಡಿ, ಸಂಶೋಧನೆಯನ್ನು ಮಾಡಿ ಅಂತ ಅವರು ಹೇಳಿದಾಗ ಅದಕ್ಕೆ ಅವರು ಧನ ಸಹಾಯವನ್ನು ಕೂಡ ಯೂನಿವರ್ಸಿಟಿಯ ಕಡೆಯಿಂದ ಮಾಡಿಸಿದ್ದಾರೆ. ಹಾಗಾಗಿ ಅದರ ಪುಸ್ತಕ, ಅದು ಬೇರೆ ಬೇರೆ ಕಾಂಡ, ಅಯೋಧ್ಯಕಾಂಡ, ಕಿಷ್ಕಿಂಧಾಕಾಂಡ, ಅರಣ್ಯಕಾಂಡ, ಸುಂದರಕಾಂಡ, ಯುದ್ಧಕಾಂಡ ಅಂತ ಇಷ್ಟು. ಉತ್ತರಕಾಂಡಕ್ಕೆ ಅವರದ್ದು ವ್ಯಾಖ್ಯಾನ ಇಲ್ಲ. ಹಾಗೆ ಅದರ ಬಿಡುಗಡೆಯ ಕಾರ್ಯಕ್ರಮ ಇವತ್ತು ಇಟ್ಟುಕೊಂಡಿದ್ದೇವೆ. ಎರಡನೆಯದ್ದು ಬಹಳ ಅಪರೂಪವಾಗಿ ನಮಗೊಂದು ಸಿಕ್ಕಿದಂತಹ ಒಂದು ಅವಕಾಶ ಅಂದರೆ, ಇಲ್ಲಿಯೇ ಪೂರ್ಣಪ್ರಜ್ಞ ಸಂಶೋಧನಾ ಮಂದಿರದಲ್ಲಿ 3 ತಿಂಗಳ ಪರ್ಯಂತವಾಗಿ PhD ಕೋರ್ಸ್ ವರ್ಕ್, ಭಾರತದ ವಿವಿಧ ಭಾಗದಿಂದ 60 ವಿದ್ಯಾರ್ಥಿಗಳು ಇಲ್ಲಿಯೇ 3 ತಿಂಗಳಿದ್ದುಕೊಂಡು, ಈಗ UGCಯ ನಿಯಮ ಪ್ರಕಾರವಾಗಿ PhD ಪದವಿ ಸಿಗಬೇಕು ಅಂತಾದರೆ 6 ತಿಂಗಳು ಕಡ್ಡಾಯವಾಗಿ ಅವರು ಒಂದು ಕಡೆಯಲ್ಲಿದ್ದು ಆ PhDಯಲ್ಲಿ ಸಂಶೋಧನಾ ಬೇಕಾದಂತಹ ವಿದ್ಯೆಯನ್ನು ಕಲಿತೇ ಅವರು ಮತ್ತೆ ಮುಂದುವರಿಸಬೇಕು ಅಂತ UGCಯ ನಿಯಮ. ಹಾಗಾಗಿ ಒಂದೇ ಸಂದರ್ಭದಲ್ಲಿ ಮೊನ್ನೆ 20ರಿಂದ ಅದರ ಪ್ರಾಯೋಗಿಕ ಪ್ರಾರಂಭವಾಗಿ ಇವತ್ತಿನಿಂದ ಅದರ ಉದ್ಘಾಟನಾ ಸಮಾರಂಭವೂ ಕೂಡ ಆಗ್ತಾ ಉಂಟು. 5 ಕಡೆಯಲ್ಲಿ ಆಗ್ತಾ ಉಂಟು. ಅದರಲ್ಲಿ ನಮಗೆ ಹೆಮ್ಮೆಯ ವಿಷಯ ಅಂದರೆ, ದಕ್ಷಿಣ ಭಾರತದಲ್ಲಿ ಆಗುವುದು ಕೇವಲ ಪೂರ್ಣಪ್ರಜ್ಞ ವಿದ್ಯಾಪೀಠದಲ್ಲಿ ಮಾತ್ರ. ಇದು ನಮಗೆ ಬಹಳ ದೊಡ್ಡ ಹೆಮ್ಮೆಯ ವಿಷಯ. ಅದು ಶ್ರೀಯುತ ಕುಲಪತಿಗಳಾದ ಶ್ರೀನಿವಾಸ ವರ್ಕೇಡಿ ಆಚಾರ್ಯರು ಅವರು ತಾವು ಓದಿದಂತಹ ಮಾತೃ ಸಂಸ್ಥೆ, ಅದು ಇಲ್ಲಿಯೂ ಕೂಡ ಒಳ್ಳೆಯ ಕಾರ್ಯಕ್ರಮಗಳು ಆಗುವುದು ಪ್ರಪಂಚಕ್ಕೆ ಗೊತ್ತಾಗಬೇಕೆಂಬ ದೃಷ್ಟಿಯಿಂದ ಅವರು ಇಲ್ಲಿ ಮಾಡಲಿಕ್ಕೆ ಸೂಚನೆ ಮಾಡಿದರು. ಗುರುಗಳ ಹತ್ತಿರ ಕೇಳಿದ ಗುರುಗಳು ಸಂತೋಷದಿಂದ ಒಪ್ಪಿಕೊಂಡು ಮಾಡಿ ಅಂತ ಹೇಳಿದರು. ಹಾಗಾಗಿ ಇಲ್ಲಿ 3 ತಿಂಗಳು ವಿದ್ಯಾರ್ಥಿಗಳು ಇಲ್ಲಿಯೇ ವಸತಿ, ಊಟ ಎಲ್ಲ ಮಾಡಿಕೊಂಡು ಇಲ್ಲಿಯೇ ಅವರಿಗೆ ನಾವೇ ಪಾಠದ ವ್ಯವಸ್ಥೆಗಳೆಲ್ಲ ಮಾಡಿದ್ದೇವೆ. ಅದು ಸೂಚನೆ ಕೊಟ್ಟ ಪ್ರಕಾರ ಆ ರೀತಿಯ ಒಂದು ಕಾರ್ಯಕ್ರಮ. ಇನ್ನೊಂದು ನಾವು ನಡೆಸಲೇಬೇಕಾಗಿದ್ದಂಥ ಒಂದು ಕಾರ್ಯಕ್ರಮ,
ಶ್ರೀನಿವಾಸ ವರ್ಕೇಡಿಯವರು ದೊಡ್ಡ ಸಾಧನೆಯನ್ನು ಮಾಡಿದ್ದಾರೆ. ನಮಗೆ ಅವರು ಇವತ್ತಿಗೂ ವರ್ಕೇಡಿ ಅಷ್ಟೇ, ಆದರೆ ಲೋಕಕ್ಕೆ ಅವರು ಶ್ರೀನಿವಾಸ ವರ್ಕೇಡಿ, ಪ್ರೊಫೆಸರ್ ಶ್ರೀನಿವಾಸ ವರ್ಕೇಡಿ, ಕುಲಪತಿ ಶ್ರೀನಿವಾಸ ವರ್ಕೇಡಿಯವರು. ಹಾಗಾಗಿ ಅವರ ಸಾಧನೆ ಬಹಳ ಮೇರು. ವಿದ್ಯಾಪೀಠದ ಒಳಗೆ ಕೂತವರಿಗೆ ಗೊತ್ತಾಗ್ತಾ ಇಲ್ಲ, ಹೊರಗಿದ್ದವರಿಗೆ ಅವರ ಸಾಧನೆ ಎಷ್ಟು ಅಂತ ಗೊತ್ತಾಗ್ತಾ ಉಂಟು. ಹಾಗಾಗಿ ಅವರಿಗೆ 50 ವರ್ಷ ಸಂದಿದೆ. ಆ 50 ವರ್ಷ ಸಂದರ್ಭದಲ್ಲಿ ಅವರ ಸಾಧನೆಯನ್ನು ಗುರುತಿಸಿ, ಅವರ ಸಾಧನೆ ಉಳಿದವರಿಗೆ ಅವರು ನನಗೆ ಬೇಡವೇ ಬೇಡ, ನಾನೇನು ಸಾಧನೆ ಮಾಡಿದ್ದೇನೆ ಅಂತ ನನಗೆ ಸನ್ಮಾನ ಮಾಡ್ತೀರಿ, ನನಗೆ ಸಂಕೋಚ ಆಗ್ತದೆ ಅಂತ ಹೇಳಿದರು. ಆದರೂ ಕೂಡ ಅವರ ಸಾಧನೆಯನ್ನು ಗುರುತಿಸಿ ಆ ಸಾಧನೆ ಇನ್ನೊಬ್ಬರಿಗೆ ಸ್ಫೂರ್ತಿಯಾಗಲೆಂಬ ದೃಷ್ಟಿಯಿಂದ ಅವರಿಗೊಂದು ಸನ್ಮಾನದ ಕಾರ್ಯಕ್ರಮವನ್ನು ಕೂಡ ನಾವು ಹಮ್ಮಿಕೊಂಡಿದ್ದೇವೆ. ಹೀಗೆ 3 ಕಾರ್ಯಕ್ರಮಗಳು ಸೇರಿ ಇಲ್ಲಿ ನಡೀತಾ ಉಂಟು. ಕೇವಲ ಧರ್ಮಾಕೂತ ಮಾತ್ರ ಅಲ್ಲ, ಇನ್ನೂ ಕೆಲವರು ಸಂಶೋಧನೆ ಮಾಡಿದಂತಹ ಪುಸ್ತಕವು ಕೂಡ ಬಿಡುಗಡೆ ಆಗ್ತಾ ಉಂಟು. ಅದರಲ್ಲಿ ಸುಧೀಂದ್ರಾಚಾರ್ಯರು ವಿದ್ಯಾಪೀಠದವರೇ, ಅವರು ಸಂಶೋಧನೆ ಮಾಡಿದಂತಹ ತತ್ವಚಿಂತಾಮಣ್ಯಾಲೋಕ ಎಂಬಂತಹ ಗ್ರಂಥ, ಹಾಗೆ ಶ್ರೀಯುತ DA ಮೋಹನ್ ರಾವ್ ಇವರು ಸಂಶೋಧನೆ ಮಾಡಿದಂತಹ ಹರಿವಾಯುಸ್ತುತ್ಯಾದಿ ಷಡ್ಗ್ರಂಥಾ ಎಂಬಂತಹ ಒಂದು ಪುಸ್ತಕದ ಬಿಡುಗಡೆಯೂ ಕೂಡ ಆಗ್ತಾ ಉಂಟು. ಹೀಗೆ ಈ ಪುಸ್ತಕ ಬಿಡುಗಡೆಯ ಕಾರ್ಯಕ್ರಮ ಇಲ್ಲಿ ನಡೀತಾ ಇದೆ. ಅದರ ಪರಿಚಯವನ್ನು ಸ್ವಲ್ಪ ಆ ಪುಸ್ತಕದ ಸಂಶೋಧನೆ ಮಾಡಿದವರೇ ಮಾಡಬೇಕು ಅಂತ, ಕೇವಲ 2 ನಿಮಿಷ 3 ನಿಮಿಷ 5 ನಿಮಿಷದ ಒಳಗೆ ಎಲ್ಲ ಮುಗಿಸಬೇಕು. ಹಾಗಾಗಿ ಇಲ್ಲಿ ನಮಗೆ ಈ ಧರ್ಮಾಕೂತದ ಬಗ್ಗೆ ಹೇಳಲಿಕ್ಕೆ ತುಂಬ ಉಂಟು. ನಾನು ಒಂದು ಸಂಪಾದನೆ ಮಾಡಿದವನು, ಮಾಧವಾಚಾರ್ಯರು ಮಾಡಿದ್ದಾರೆ. ಏಕಃ ವ್ಯಕ್ತಿ ಅಹಂ ಅಪರಃ ಮಾಧವಾಚಾರ್ಯ ತಥೈವ ಸಂಶೋಧನಂ ರಂಗನಾಥಾಚಾರ್ಯ ಮಹಾಭಾಗಾಃ ಅಪಿ ಕೃತವಂತಃ. ತಥಾಪಿ ರಂಗನಾಥ ಮಹಾಭಾಗಾನ್ ಇದಾनीं ಪ್ರಾರ್ಥಯೆ. ಸಹ ಏಕಃ ಏವ ಇದಾनीಂ ಪರಿಚಯಂ ದದಾತಿ. ತದನಂತರಂ ಸುಧೀಂದ್ರ ಮಹಾಭಾಗಾಃ, ತದನಂತರಂ ಮೋಹನ್ ರಾವ್ ಮಹಾಭಾಗಾಃ ದದಾತಿ. ಅತಃ ರಂಗನಾಥ ಮಹಾಭಾಗಾನ್ ಪ್ರಾರ್ಥಯೆ. ते अयोध्याकाण्डमधिकृत्य किञ्चित् परिचयं ते सः ददाति इति अहं तान् प्रार्थये. रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः. अधिमंचम आसने आसीनान परमपूज्यान श्री श्री विश्वप्रसन्न तीर्थ श्रीमच्चरणान सभक्ति श्रद्धं साष्टांग पुरस्सरं प्रणिपत्य तथा केंद्रीय संस्कृत विश्वविद्यालयस्य कुलपति महोदयं नानाशास्त्र विशारदं प्रशासन चतुरं वर्खेडी श्रीनिवास वर्खेडी महोदयं प्रणिपत्य अत्र स्थितान् अन्यान्य विदुषश्च अभिवन्द्य अत्र कोर्स् तत्र कार्यशाला त्रैमासिक कार्यशालायाम् आगतान् विद्यार्थिनश्च अभिवन्द्य इदानीं रामायण अयोध्याकाण्डीय धर्माकूत व्याख्यान वैशिष्ट्यमधिकृत्य कानिचन वचनानि वक्तुम् अहम् अभिलषामि. 24,000 श्लोकात्मकः अयं रामायणग्रन्थः. रामायणस्य रमणीयतां श्रुत्वा केव तत्र न प्रवर्तन्ते. रामकथा अतीव रम्या वर्तते. श्रुत्वा रामकथां रम्यां शिरः कस्य न कम्पते इति प्राचीनैः उक्तमस्ति. एतादृश वाल्मीकिरामायणस्य नैकानि व्याख्यानि वर्तन्ते. तिलकव्याख्यानं, शिरोमणिव्याख्यानं, सत्यधर्मीयव्याख्यानं, सत्यवरव्याख्यानम् इति नाना व्याख्यानानि सन्ति. परन्तु सस्वपि बहुषु व्याख्यानेषु धर्माकूतव्याख्यानस्य इदं वैशिष्ट्यं वर्तते. यत्र धर्मविषये सन्देहः भवति तस्य निष्कासनम् अत्र त्र्यम्बकराय मखिना कृतमस्ति. अस्य ग्रन्थकर्ता त्र्यम्बकराय मखि. धर्मविशेषतः रामायणस्य बहूनि व्याख्यानानि उपलभ्यन्ते. परन्तु विशेषतः धर्मविषये धर्मनिरूपणाय प्रवृत्तमिदम् इति आदावेव तेन व्याख्यात्रा कथितमस्ति. धर्मविषये
यत्र यत्र संशयः भवति तत्र अस्य व्याख्यानम् अध्येतॄणां रामायण अध्येतॄणां बहूपकरोति। तत्र काश्चन समस्याः भवन्ति, तासां समस्यानाम् अत्यद्भुततया परिहारः अनेन दत्तो वर्तते। तत्र रामायणे श्रीरामः पितृवाक्यपरिपालनाय यदा वनं गन्तुं निश्चिनोति तदा पतिव्रता सीता आगत्य कथयति, राम त्वया साकम् अहमपि आगमिष्यामीति। तेन साकं वनं गन्तुं सीतापि सिद्धा अभूत्। तद्दृष्ट्वा रामः स्वभार्यायां प्रीत्या कथयति, सीते त्वया अत्रैव स्थातव्यं, वनवासं प्रति त्वया वनं प्रति त्वया सर्वथा न आगन्तव्यं, यतोहि वनवासे नैकक्लेशाः बाधन्ते, कोमलाङ्ग्या त्वया तत् सोढुं न शक्यते, त्वम् अत्रैव स्थित्वा कौसल्यादिमातॄः शुश्रूषस्व अथवा तव पितुः गृहं गत्वा तत्र सुखं तिष्ठ इति। तदा सीता कथयति, राम नाहं तथा यथा भवान् चिन्तयति, सत्यवन्तम् अनुव्रतां सावित्रीमिव मां विद्धि इति। अस्मिन् विषये रामायणे श्लोकः वर्तते, द्युमस्येन सुतं वीरं सत्यवन्तम् अनुव्रतां सावित्रीमिव मां विद्धि त्वम् आत्मवशवर्तिनीं। सत्यवन्ताम् अनुव्रता या सावित्री वर्तते तादृशी सावित्रीव मां विद्धि। सावित्री सत्यवान यत्र यत्र गच्छति तत्र तत्र सा गच्छति स्म, सर्वथा सत्यवन्तम् अनुससार सावित्री। तथैव अहमपि त्वामेव अनुसर्तुम् इच्छामि, त्वया वनं प्रति गम्यते चेत् अहमपि त्वया साकम् आगच्छामि इति। अत्र सावित्रीमिव मां विद्धि त्वम् आत्मवशवर्तिनीमिति सावित्री दृष्टान्तं ददाति सीता। अत्र एकः प्रश्नः समुदेति, पतिव्रता स्त्रियः बह्व्यः वर्तन्ते, अहल्या, द्रौपदी, तारा, मण्डोदरी, दमयन्ती, लोपामुद्रा, नैकाः स्त्रियः वर्तन्ते। एवञ्च अन्यासु बह्वीषु पतिव्रतासु स्त्रीषु सतीषु सावित्र्या एव दृष्टान्तत्वेन अत्र उपादानं कविना किमर्थं कृतम्? अस्य प्रश्नस्य समीचीनम् उत्तरम् अस्माभिः न ज्ञायते एव, परन्तु अस्य समीचीनं समाधानम् अत्र धर्माकूतकृता त्र्यम्बकरायमुखिना दत्तमस्ति। सावित्री पञ्चकारणतः अत्र सावित्र्याः उल्लेखः कृतः। सावित्री न केवलम् आत्मानम् उद्धृतवती, श्वशुरम् उद्धृतवती, श्वश्रूम् उद्धृतवती, पितरम् उद्धृतवती, एवञ्च सर्वान् उद्धृतवती एते। अतः एव वदति पञ्चकारणतः एव अत्र सावित्र्या उल्लेखः कृतः अस्ति। यदा सत्यवतः प्राणान् नेतुं यमः आगच्छति तत्र काष्ठछेदनादिकं कृत्वा श्रान्तः भूत्वा यदा सुष्वाप तदा तस्य मरणकालः सन्निहितोऽभूत्। साक्षात् यम एव पाशधारी यम एव सत्यवतः प्राणान् नेतुम् तत्र आगतः। तदा सावित्री तं दृष्ट्वा पृच्छति, किमर्थं दूतान् न प्रेषितवान् असि? सर्वदा सामान्यतः प्राणहरणाय दूतानेव प्रेषयति यमः, अत्र तु दूताः न प्रेषिताः यमेन, स्वयं सत्यवतः प्राणान् आहर्तुं सदा आगतः। तं दृष्टवती, यतोहि सत्यवती पतिव्रता अस्ति किल, पतिव्रता स्त्रियः यमस्य दर्शनं न अस्वाभाविकं। तदा यमं पृष्टवती, दूतान् किमर्थं न प्रेषितवान्, स्वयमेव किमर्थम् आगतोऽसि इति। तदा यमः वदति, त्वं पतिव्रता स्त्री असि, अयं च महाधर्मिष्ठः अस्ति, धर्मिष्ठः अयं न दूतैः नेतुं शक्यते, अतः अहमेव स्वयम् आगतोऽस्मि इति। अनेन सत्यवत्याः पातिव्रत्यं कीदृशम् उच्चतमम् आसीत् इति ज्ञायते। परन्तु सत्यवती तस्मिन् यद् यमः पाशस्य साहाय्येन प्राणान्
विकृष्य यमलोकं प्रति गतवान् आसीत् यमलोकगमनाभिभूत् तदा तम् अनुससार यत्र यत्र यमः गच्छति तत्र तत्र अनुसृतवती सावित्री तदा तयोर्मध्ये संवादः अभूत् अस्याः भाषणं वचनं श्रुत्वा सन्तुष्टो भूत् एकं वरं वरयस्व इति एवं वरपञ्चकं यमः सावित्री दत्तवान् वरपञ्चकेन स्व अभीष्टं सर्वं प्राप्तवती आत्मानम् उद्धृतवती यतोहि पतिप्राप्ति अन्ततः तस्याः पतिप्राप्तिर्भूत् अतः श्रेष्ठप्राप्तिर्भूत् तथा श्वशुरः तत्र अन्धः आसीत् तस्य नेत्रप्राप्तिरभूत् तथा श्वशुरः राज्यभ्रष्टः आसीत् तस्य राज्यप्राप्तिः अभूत् तथा स्वपितुः पुत्राः नासन् पुत्रप्राप्तिरभूत् एवं वरपञ्चकेन यमसकाशात् वरपञ्चकं लब्ध्वा सर्वं प्राप्तवती सर्वान् उद्धृतवती आत्मानम् उद्धृतवती यतोहि स्त्रियः तावत् पतिः प्रत्यक्षदेवता पतिः आवश्यकी किल तत्र राज्यप्राप्तिरभूत् स्वपितुः पुत्रप्राप्तिरभूत् सर्वम् अभूत् यदि पतिः नास्ति चेत् समीचीनं न भवति अतः अन्ततः एतत् सर्वं त्वया दत्तं मुख्यभूतं पतिप्राणः एव न दत्तः इति सः शोकं प्रकटीचकार तदा यमः पतिप्राणमपि दत्तवान् एवञ्च आत्मोद्धारं कृतवती श्वशुरोद्धारं कृतवती श्वश्रोः उद्धारं कृतवती एवं पितुः उद्धारं कृतवती राज्यभ्रष्टः आसीत् श्वशुरः तस्य उद्धारं कृतवती एवं पञ्चानाम् उद्धारं कृतवती इत्यतो हेतोः अत्र अन्यासु बह्वीषु पतिव्रतासु स्त्रीषु सस्वपि तान् अविगणय्य अत्र विशेषतः सावित्र्याः एव दृष्टान्तत्वेन उपादानं वाल्मीकिना कृतम् इति धर्माकृतकृता वाल्मीकेः यः आकूतः वर्तते सः सम्यक् प्रकाशितः वर्तते एवम् अन्यान् स्थलेषु भरतः यथा मातरं निन्दति तदा मातृनिन्दा भरतेन कृता किल इति शङ्कायां मातृनिन्दा अथ गुरोरप्यवलिप्तस्य कार्याकार्यं अजानतः भवति धर्मशास्त्रम् इति तत्र अन्यान्यप्रमाणानि उदाहृत्य मातृनिन्दायामपि कृतायामपि तस्य दोषः न भवति इति अनेन व्याख्यात्रा सम्यक् समर्थितमस्ति एवम् अन्यान्य उदाहरणानि अत्र बहुत्र लभ्यन्ते तथापि अवकाशः अल्पः वर्तते इत्यतो हेतोः अधिकं वक्तुं नाहम् अभिलषामि एतावदेव उक्त्वा अहं वाग्व्यापारात् उपरामामि अन्ततः वेदिकायां विराजमानानां गुरुचराणानां पुनरेकवारं सभक्तिश्रद्धं प्रणम्य वाग्व्यापारात् विरम्यते पातिव्रत्याः महिमानं सम्यक् वर्णितवन्तः तथैव तत्र धर्माकूतव्याख्यानमध्ये